अथ षष्ठोऽध्यायः। ॐ वयगुं सोमव्रते तव मनस्तनूखो बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सह स्वस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमः जवदेवं त्र्यम्बकं जथानो वयसस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाय यात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेघाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव वन्दनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजपतोतिः अवततधन्वापि नाकावसः कृत्तिवासा अहिगुं सन्नः शिवोतिः त्रयायुखं जमदग्नेः कश्यपस्य त्रयायुखं जद्देवे खुत्र्यायुखं तन्नो अस्तु त्रयायुखम् शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहिगुंसिः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय स्पोकाय सुप्रजास्त्वाय सुवीर्जाय ॐ न तं विदाथ ज इमा जजान्याद्युग्माकमन्तरं बभूव निहारेण प्रावृता जलप्या चासुत्रेप उक्तशास्त्रन्ति विश्वकर्मा जजनिष्ठदेव आदिगन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनाम पाङ्गर्वं व्यददात् पुरुत्रा ॐ उग्रश्च भीमश्च द्वान्तश्च धूनिश्च साहसवांश्चाभियुग्वाच विक्षिपः स्वाहा अग्निगुं हृदयेन शनिगुं हृदयाग्नेन पशुपतिं कृष्णहृदयेन भवञ्जग्नाः सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः पशव्येनोग्रं देवं वनिष्ठुना वसिष्ठः नुः शिङ्गीनि ओष्याभ्याम् उग्रं लोहितेन मित्रगुं सौव्रत्येन रुद्रदौर्वत्येनेन्द्रं प्रकीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्वं महादेवस्य कज्जत् कृच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहास्तभ्यः स्वाहास्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा बियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा वेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा इति रुद्रे षष्ठोऽध्यायः।